गणेशाय नमः। अथ श्री पंचमुखी हनुमत् हृदय स्तोत्रम्। श्री सीतारामचन्द्राभ्यां नमः। विनियोगः। ॐ अस्य श्री पंचवक्त्र हनुमत् हृदय स्तोत्रमन्त्रस्य भगवान् श्रीरामचन्द्र ऋषिः, अनुष्टुप् छन्दः, श्री पंचवक्त्र हनुमान देवता, ॐ बीजं रुद्रमूर्तये इति शक्तिः, स्वाहा कीलकं, श्री पंचवक्त्र हनुमद्देवता प्रसादसिद्ध्यर्थे जपे विनियोगः। ऋष्यादिन्यासः। ॐ ह्रां अञ्जनासुताय अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ ह्रूं वायुपुत्राय मध्यमाभ्यां नमः। ॐ ह्रैं अग्निगर्भाय अनामिकाभ्यां नमः। ॐ ह्रौं रामदूताय कनिष्ठिकाभ्यां नमः। ॐ ह्रः पंचवक्त्र हनुमते करतलकरपृष्ठाभ्यां नमः। करन्यासः। ॐ ह्रां अञ्जनासुताय हृदयाय नमः। ॐ ह्रीं रुद्रमूर्तये शिरसे स्वाहा। ॐ ह्रूं वायुपुत्राय शिखायै वषट्। ॐ ह्रैं अग्निगर्भाय कवचाय हुं। ॐ ह्रौं रामदूताय नेत्रत्रयाय वषट्। ॐ ह्रः पंचवक्त्र हनुमते अस्त्राय फट्। ॐ भूर्भुवः स्वरोमिति दिग्बन्धः। अथ ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखैः प्रशस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम्। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षण सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्र बंध भगवन आहतासुरनायक भक्तकल्प महाभुज। भूतवेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसम्भव। नमः पम्पावनचर ऋष्यमूककृतालय धान्यमाली शापहर कालनेमिनिबर्हण सुवर्चला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीहनुमद्देवार्पणमस्तु। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षण सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थकाममोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रबन्ध भगवन् आहतासुरनायक भक्तकल्प महाभुज भूतवेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमाली शापहर कालनेमिनिबर्हण सुवर्चला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीहनुमद्देवार्पणमस्तु। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकर्ण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षण। सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत। अर्जुनध्वज संवास कृष्णार्जुन सुपूजित। धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक। ब्रह्मास्त्र बंध भगवन आहतासुरनायक। भक्तकल्प महाभुज भूतबेतालनाशक। दुष्टग्रह हरानन्त वासुदेव नमोऽस्तु ते। श्रीराम कार्ये चतुर पार्वती गर्भसंभव नमः। पम्पावनचर ऋष्यमूककृतालय धान्यमाली शापहर कालनेमि निबर्हण। सुवरचला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीहनुमद्देवार्पणमस्तु। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकर्ण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव। नमः सुग्रीव सचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षण। सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत। अर्जुनध्वज संवास कृष्णार्जुन सुपूजित। धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक। ब्रह्मास्त्र बंध भगवन आहतासुरनायक। भक्तकल्प महाभुज भूतबेतालनाशक। दुष्टग्रह हरानन्त वासुदेव नमोऽस्तु ते। श्रीराम कार्ये चतुर पार्वती गर्भसंभव। नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमाली शापहर कालनेमि निबर्हण। सुवर्चला प्राणनाथ रामचंद्र परायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीहनुमद्देवार्पणमस्तु। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकर्ण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षण। सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत। अर्जुनध्वज संवास कृष्णार्जुन सुपूजित। धर्मार्थकाममोक्षाख्य पुरुषार्थ प्रवर्तक। ब्रह्मास्त्रबन्ध भगवन् आहतासुरनायक। भक्तकल्प महाभुज भूतबेतालनाशक। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसम्भव। नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमाली शापहर कालनेमिनिबर्हण। सुवर्चला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदयं पठते नित्यं सौब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीहनुमद्देवार्पणमस्तु। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीतासन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थकाममोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रबन्ध भगवन् आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रह हरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसंभव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमाली शापहर कालनेमिनिबर्हण सुवर्चला प्राणनाथ रामचन्द्रपरायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीहनुमद्देवार्पणमस्तु। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय मास संवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षण सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्र बंध भगवन आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रह हरानंत वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भसंभव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमाली शापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीहनुमद्देवार्पणमस्तु। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय मास संवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षण सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्र बंध भगवन आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रह हरानंत वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमाली शापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीहनुमद्देवार्पणमस्तु। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वरसौम्यमुखे क्षण सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्र बंध भगवन आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रह हरानंत वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पंपावनचर ऋष्यमूककृतालय धान्यमाली शापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीहनुमद्देवार्पणमस्तु। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वरसौम्यमुखे क्षण सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक। ब्रह्मास्त्रबन्ध भगवन् आहतासुरनायक भक्तकल्प महाभुज भूतवेतालनाशक दुष्टग्रह हरानन्त वासुदेव नमोऽस्तु ते। श्रीराम कार्ये चतुर पार्वती गर्भसंभव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमाली शापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीहनुमद्देवार्पणमस्तु। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षण सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्र बंध भगवन् आहतासुरनायक भक्तकल्प महाभुज भूतवेतालनाशक दुष्टग्रह हरानन्त वासुदेव नमोऽस्तु ते। श्रीराम कार्ये चतुर पार्वती गर्भसंभव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमाली शापहर। कालनेमिनिबर्हण सुवर्चला प्राणनाथ रामचन्द्रपरायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीहनुमद्देवार्पणमस्तु।